शुद्धोदकस्नानं समर्पयामि। ये हात काढ ना, हार फोडून घे. खाली सुट्टी फुलं असते. स्नानार्थं प्रतिगृह्यतां शुद्धोदकस्नानं समर्पयामि। सर्वभूतानां शुद्धोदकस्नानं समर्पयामि। अभिषेकं गौर्यातपणं मूलानि गर्भाणु वन्दीनि मनुष्यलोके ततोपलभ्यते नान्दो न जातेन अश्वत्थमेनं सुविरूढमूलामसङ्गशस्त्रेण दृढेन चित्वा पदं तत्परिवार्गिदिव्यं यस्मिन् गता निवर्तन्ति भूयाः तमेव पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसुता प्राणीमानमोहाजसङ्गदोषाध्यात्मनित्यानुरक्तकामाः विमुक्तानुगदुःखदौर्नेन गच्छन्त भूया परमं व्यन्ततः सूर्यो न शशाङ्को न पावकः इति गतवान् निवर्तन्ते तद्धाम परमं मम जीवलोके जीवभूतस्य मनश्शस्तानीन्द्रियाणि प्रकृतिस्थानि कर्षतीरन्यतमाप्नोति यच्चास्विक्रामदेशुरः वैदानि संयाति वायुर्गन्धानि वासयामि रसनं घ्राणमेव अधिष्ठाय मनश्चाय विषयानुपसेवते मन्दं भुञ्जानन् वा विमूढानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा युगनिचैनं पश्यन्त्यात्मन्यवद्यात्मानो नैनं पश्यन्ति चेदसा नित्यगतं देशं जगद्भासते किला यश्चन्द्रमशेषामो विद्धि मामकं भूतानि धार्याभिमुषामि भूत्वा रसात्मकः स्थानरो भूत्वा प्राणिनां देवायुक्त पचाम्यन्नं चतुर्विधा सर्वैरहमेव वेद्यो वेदान्तु कृतिवेदविदेव सर्वाणि भूतानि कुटस्थोऽक्षर उच्यते परमात्मे विवर्तव्य ईश्वरः